अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्रिणे नरेन्द्रमोदिने इस्राएल् देशीयं सर्वोच्चं संसदीय सम्माननं स्पीकर ऑफ द नेसेट मेडल इत्येतेन पदकेन कृतं सम्माननम्। इस्राएल् देशीये संसदि सम्बोधनकर्ता प्रथमः भारतीयः संवृत्तः प्रधानमन्त्री नरेन्द्र मोदी। प्रधानमंत्री नरेन्द्र मोदी इस्राएल यात्रायाः द्वितीये दिने अद्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्यनेन सह कुर्यात् द्विपक्षीयवार्तां। देशयोः मिथः प्रमुखेषु सहमतिज्ञापनेषु भवेत् हस्ताक्षरम्। भारते इस्राएल देशयोः मैत्री भवेत् इतोपि सुदृढा। पश्चिम बंगाल राज्ये विशेष गहन पुनरीक्षण क्रमस्य अंतर्गतं प्रतीक्षा सूचीबद्धानां 6 लाख प्रकरणानां वादश्रवण प्रसंगे कलकत्तोच्च न्यायालयस्य मुख्य न्यायाधीशस्य राज्य प्रशासनस्य अथ निर्वाचन आयोगस्य प्रमुखम् उपवेशनमद्य पश्चिम बंगाल ओडिशा झारखंड राज्यानां न्यायाधीश सूच्यां भवेत् चर्चा। संयुक्त राज्य अमेरिका देशस्य अस्ति विशेष कथनं पुनः परमाण्वस्त्रस्य निर्माणार्थं प्रयासरतः ईरान देशः। जेनेवा इत्यत्र उभयोः देशयोः मिथः आगामि चरणीयायाः वार्तायाः पूर्वं संयुक्त राज्य अमेरिका देशस्य उपराष्ट्रपतिनः कथनं। संयुक्त राज्य अमेरिका देशस्य पार्श्वे अस्ति दृढप्रमाणम्। T20 वर्ल्ड कप इत्याख्यायां प्रतियोगितायाम् अद्य भारतीय दलं जिम्बाब्वे दलेन सह स्पर्धेत। उपान्त्यचक्र प्राप्तेः लक्ष्यमादाय विजयार्थं सर्वात्मना यतेत भारतीयं दलम्। प्रधानमंत्री नरेन्द्र मोदी इस्राएल देशस्य सर्वोच्च संसदीय सम्माननेन विभूषितः जातः। इस्राएल देशस्य संसदाध्यक्षः प्रधानमन्त्रिणे एतत् सम्माननं प्रदत्तवान्। विशिष्टम् अवधानयोग्यं च एतत् यत् प्रधानमंत्री नरेन्द्र मोदी स्पीकर ऑफ द नेसेट इत्याख्यस्य सम्माननस्य प्राप्तिकर्ता प्रथमः विश्वनेता संवृत्तः। भारत इस्राएल देशयोः रणनीतिकसम्बन्धानां दृढीकरणार्थं प्रधानमन्त्रिणः असाधारणयोगदानार्थं नेतृत्वार्थं च एतत् सम्माननं प्रदत्तं गतम्। प्रधानमंत्री मोदी विश्वस्य तेषु अङ्गुलीगण्येषु नेतृषु सम्मिलितः जातः यः इस्राएल फिलिस्तीन इत्येताभ्यां द्वाभ्यामपि शीर्षसम्माननेन सम्माननम् आप्तवान्। 18अधिक-2000तमे वर्षे प्रधानमन्त्रिणे द ग्रैंड कॉलर ऑफ द स्टेट ऑफ पैलेस्टाइन इत्याख्यं सम्माननम् अपि प्रदत्तमासीत्। कस्यापि वैश्विकनेत्रे प्रदत्तं गतम् एतत् सर्वोच्चं फिलिस्तीन देशीयं सम्माननमस्ति। इस्राएल संसदा स्पीकर ऑफ द नेसेट मेडल इत्यनेन सम्माननं समवाप्य प्रधानमंत्री नरेन्द्र मोदी एक्स इत्येतस्मिन् जनसञ्चारपटले लिखितवान्। नेसेट द्वारा सम्माननं प्राप्य अहम् अत्यन्तं गौरवान्वितः अस्मि। अहं विनम्रतया कृतज्ञतया च एतत् स्वीकरोमि। एतत् सम्माननं व्यक्तिविशेषाय समर्पितं नास्ति, अपितु भारते इस्राएल देशयोः मिथः स्थिरमैत्रीं प्रति समर्पितमस्ति। उभाभ्यां देशाभ्यां मार्गदर्शन प्रदातृमूल्यानां प्रतीकरूपं हि एतत्। प्रधानमंत्री नरेन्द्र मोदी इस्राएल देशस्य येरुशलम इत्यत्र प्रविधि संबद्धां विशिष्टां प्रदर्शनीम् अवलोकितवान्। एतस्यां प्रदर्शन्याम् इस्राएल देशस्य उच्च प्रविधि क्षमताः प्रदर्शिताः सन्ति। एतस्मिन् अवसरे इस्राएल देशस्य प्रधानमंत्री अपि तत्र उपस्थितः आसीत्। तावत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः इस्राएल देशस्य यात्रायाः अद्य द्वितीयं दिनमस्ति। प्रधानमंत्री मोदी अद्य अनेकेषु कार्यक्रमेषु तत्र सहभागितां कुर्यात्। याद वाशेम् इत्यत्र होलोकास्ट पीडितेभ्यः असौ श्रद्धाञ्जलिम् अर्पयेत् अथ आगन्तुकपञ्जिकायां हस्ताक्षरं च कुर्यात्। इतः परं प्रधानमंत्री इस्राएल देशस्य राष्ट्रपतिना आइजैक हर्जोग इत्यनेन सह मेलनमपि कुर्यात्। उपवेशने द्विपक्षीय सम्बन्धेषु क्षेत्रीय प्रकरणेषु अथ परस्परं सहयोगी च चर्चा भवेत्।
प्रधानमन्त्रिणा बेन्जामिन् नेतन्याहू इत्यनेन सह प्रतिनिधिमण्डलस्तरीया वार्ता अपि एतस्मिन् क्रमे जायेत। रक्षा, कृषि, जलप्रबन्धन, नवाचार, उच्चप्रविध्यादि क्षेत्रेषु सहयोगवर्धनार्थं तत्र विशेषावधानं स्यात् इति। भारतस्य प्राचीनाः गौरवशालिनः च चिकित्सापद्धतयः प्रतिजनं यावत् प्रापयितुं राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या गतदिने महाराष्ट्रराज्यस्य बोलढाणा जनपदस्य शेङ्गावक्षेत्रे ऐषमः राष्ट्रियारोग्यमेलकस्य उद्घाटनम् अकरोत्। चतुर्दिवसात्मकस्य एतस्य मेलकस्य आयोजनं भारतप्रशासनस्य आयुषमन्त्रालयस्य अथ अखिलभारतीयायुर्वेद काङ्ग्रेस् इत्येतस्य संयुक्ततत्त्वावधाने भवति। एतस्मिन् उद्घाटनसमारोहे महाराष्ट्रराज्यस्य राज्यपालः, केन्द्रीयायुषराज्यमन्त्री प्रतापराव जाधवः अथ आयुषमन्त्रालयस्य वरिष्ठाः अधिकारिणः उपस्थिताः समभवन्। समारोहे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या उक्तवती यत् आयुषपद्धतिः केवलम् उपचारमात्रं नैव प्रत्युत स्वस्थजीवनस्य मार्गः इति। हमारी परंपरा में कहा गया है, आरोग्यं परमं शुभम, अर्थात आरोग्य यानी समग्र स्वास्थ्य ही सबसे बड़े सुख है। शरीर ही समस्त कर्तव्यों को पूरा करने का प्रथम साधन है। देश को सशक्त बनाने में स्वस्थ नागरिकों की महत्वपूर्ण भूमिका है। देशवासियों को स्वस्थ रखने में आयुष चिकित्सा पद्धतियों ने अमूल्य योगदान दिया है। आयुष पद्धतियों को बढ़ावा देने से न केवल लोगों का शारीरिक और आर्थिक स्वास्थ्य बेहतर होता है, बल्कि पर्यावरण संरक्षण को भी बल मिलता है। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः जम्मूकाश्मीरस्य श्रीनगरं गतः अस्ति। तत्र असौ कश्मीर विश्वविद्यालयस्य 21तमे दीक्षान्तसमारोहे मुख्यातिथिरूपेण उपस्थितः स्यात्। अत्रावसरे उपराष्ट्रपतिः उत्तीर्णान् छात्रान् अपि सम्बोधयेत्। अवधेयं यत् उपराष्ट्रपतेः पदभारग्रहणानन्तरं तस्य जम्मूकश्मीरस्य एषा प्रथमा यात्रा भवेत् इति। केन्द्रीय गृह सहकारिता मन्त्रिणः अमितशाहस्य बिहारयात्रायाः अद्य द्वितीयं दिनमस्ति। अमितशाहस्य अनेके कार्यक्रमाः अद्य सूचीबद्धाः सन्ति। एतेषु कार्यक्रमेषु विविधानां परियोजनानाम् उद्घाटनशिलान्यासकार्यक्रमाः सम्मिलिताः सन्ति। एतेन सहैव अमितशाहः अररियास्थले वैब्रेण्ट् विलेजेस् प्रोग्राम् 2 इत्येतस्य कार्यान्वयनस्य उपवेशने अपि सहभागितां कुर्यात्। तत्रैव केन्द्रीय गृहमन्त्री अमितशाहः त्रिदिनात्मिकीं यात्रामुद्दिश्य गतदिने सीमाञ्चलक्षेत्रस्य पूर्णिया स्थितं सैन्यविमानपत्तनं प्राप्तवान् आसीत्। तत्र असौ भारतीय जनता पार्टी इत्येतस्य अथ जदयू इत्येतस्य दलस्य नेतृभिः समं संवादं कृतवान्। ततः परं केन्द्रीय गृहमन्त्री पूर्णियास्थलात् किशनगञ्जस्थलं प्रति प्रस्थितः आसीत्। पश्चिमबङ्गालराज्ये समाचर्यमाणां SIR इति विशेषगहनपुनरीक्षणप्रक्रियाम् अभिलक्ष्य अद्य मुख्यन्यायाधीशस्य सुजयपालस्य अध्यक्षतायाम् एकं महत्त्वपूर्णम् उपवेशनम् आयोजितं स्यात्। एतस्मिन् हि उपवेशने शीर्षन्यायालयस्य नवनिर्देशेषु अथ पश्चिमबङ्गाल, ओडिशा, झारखण्ड राज्यानां न्यायाधीशानां सूचीविषये चर्चा समाचरिता स्यात्। अवधेयं यत् पश्चिमबङ्गालराज्ये विशेषगहनपुनरीक्षणप्रक्रियायाः अन्तर्गतं लम्बितानां 60,00,000 विषये वादश्रवणं द्रुतगत्या सम्पूरयितुं शीर्षन्यायालयेन ओडिशा, झारखण्ड राज्ययोः न्यायाधीशानां पश्चिमबङ्गालराज्ये नियोजनार्थम् अनुमतिः प्रदत्ता आसीत्। एतदनुसारं प्रायः 400 न्यायाधीशाः पश्चिमबङ्गालराज्यं प्रति गमिष्यन्ति इति सम्भाव्यते। लोकसभाध्यक्षः ओम बिड़ला इत्येषः स्वस्य संसदीयक्षेत्रस्य बूंदी जनपदस्य डाबी क्षेत्रे विभिन्नानां 44 संख्याकानां विकासपरियोजनानां लोकार्पणं कृतवान्। एतासां परियोजनानाम् आहत्य मूल्यं 22 यावदस्ति। प्रमुखासु परियोजनासु राजकीयकन्या महाविद्यालयः सम्मिलितः अस्ति। एतेन सममेव लम्बाखोहस्थले सामुदायिकभवनस्य डाबी इत्यस्मिन् स्थले
अटलपथस्य निर्माणकार्यस्य अथ मार्गजलचिकित्सादिकार्याणामपि लोकार्पणम् असौ विहितवान्। एतस्मिन् अवसरे लोकसभाध्यक्षः ओम बिर्ला इत्येषः प्रतिपादितवान् यत् एतैः विकासकार्यैः जनता निश्चप्रचं लाभान्विता भविष्यति अथ तेषां क्षेत्राणां समग्रविकासः अपि भवेत् इति। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः जापान देशस्य यात्राक्रमे वैश्विकनिवेशसंवादस्य समारम्भं कृतवान्। जापान देशस्य राजधानीं टोक्यो नगरं सम्प्राप्य मुख्यमंत्री योगी आदित्यनाथः जापान देशे अग्रणीत्वं भजमानस्य वैश्विकवाणिज्यिकनिवेशसमवायस्य प्रबन्धकं शिगेकी तानाबे इत्येतं सम्मिल्य उत्तरप्रदेशे परिवर्तनकारी निवेशावसराणाम् अन्वेषणाय औपचारिकम् आमन्त्रणं प्रदत्तवान्। असौ उक्तवान् यत् भारतस्य सूक्ष्मलघुमध्यमोद्योगक्षेत्रगतः बृहत्तमः आधारः उत्तरप्रदेशः अस्ति, यत्र 3 कोटितः अपि अधिकं जनाः कार्यं कुर्वन्तः सन्ति इति। दिल्ली फार्मास्यूटिकल साइंसेज एंड रिसर्च यूनिवर्सिटी इत्याख्यस्य विश्वविद्यालयस्य 8मः दीक्षान्तसमारोहः आयोजितं गतः। दीक्षान्तसमारोहे एतस्मिन् फार्मा इत्येतस्य छात्रेभ्यः उपाधयः प्रदत्तं गताः। दीक्षान्तसमारोहे दिल्ल्याः उपराज्यपालः अथ एतस्य विश्वविद्यालयस्य कुलपतिः वी.के. सक्सेना इत्यसौ अपि समुपस्थितः आसीत्। एतस्मिन् अवसरे असौ कथितवान् यत् विकसितभारतस्य यात्रायाम् एतस्य संस्थानस्य विशेषयोगदानमस्ति। संयुक्तराज्यामेरिका देशस्य विशेषकथनमस्ति यत् ईरान देशः पुनः परमाण्वस्त्रस्य निर्माणार्थं प्रयासरतः अस्ति। जेनेवा इत्यत्र उभयोः देशयोः मिथः आगामिचरणीयायाः वार्तायाः पूर्वं संयुक्तराज्यामेरिकादेशस्य उपराष्ट्रपतिना एतत् कथितं यत् संयुक्तराज्यामेरिकादेशस्य पार्श्वे उक्तस्य विषयस्य सुदृढं प्रमाणमस्ति इति। T20 वर्ल्ड कप इत्याख्यायाः सुपर 8 इत्येतस्याः प्रतियोगितायाः अन्तर्गतं स्वीये द्वितीये द्वन्द्वे अद्य भारतीयदलस्य जिम्बाब्वे दलेन समं सामुख्यं भवेत्। एतस्याः प्रतियोगितायाः उपान्त्यचक्रे प्रवेशं प्राप्तुं भारतीयं दलं विजयं प्राप्नुयात् इति आवश्यकमस्ति इति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।